अष्टादशदिवसस्य नाम अस्ति वराहमिहिर स्मृतौ संस्कृत सम्भाषण शिबिरम्। वराहमिहिर एतत् सर्वं शिबिरमेव अस्माकं संस्कृतस्य कृते, संस्कृतेः कृते, अस्माकं समेषां भारतीयानां कृते अतीव गौरवपूर्णं भवति। एतत् अस्माकं विचारः वर्तते, अस्माकं सर्वेषाम्। एवमेव एतत् शिबिरम् अस्माकं कृते प्रेरणां ददातु। शिबिराणि प्रेरणां ददातु इति वयं मन्यामहे। अस्तु, अग्रे कार्यक्रमः भवतु। एवमेव वयं यदा कदा आगमिष्यामः। इदानीं स्वास्थ्यमपि सम्यक् वर्तते। इदानीम् आगमिष्यामः। भवतु शोभनम्। सुन्दरम्, अति सुन्दरम्। अहम् अति प्रसन्नः। मम मित्रं डॉक्टर मिथिलेश झा महोदयः यः मम कृते अपि संस्कृत सम्भाषणस्य कृते, वदनस्य कृते प्रेरणा दत्तवान्। वरिष्ठ प्रचारकः, सर्वदा संस्कृत भाषायाः उत्थानस्य कृते एते महोदयाः अधिकाः कार्यं कृतवन्तः सन्ति, वयं जानीमः। अद्य सौभाग्यः एषः महोदयः आगत्य विचारं प्रकटीकृतवान्, उद्देश्यम् अपि कथितवान्, अनुरोधम् अपि कृतवान्। सर्वे सदस्याः वारं वारम् आगच्छन्तु। कारणं ज्ञानं न निरर्थकं भवति यदि व्यवहारे न भवति। संस्कृत भाषायाः व्यवहारस्य कृते निरन्तरं शिबिरं भवति। इतः अनन्तरं पिण्टु महोदयः अन्य कोऽपि अस्ति विशिष्ट अतिथि वा छात्राणां प्रतियोगिता प्रारम्भं भविष्यति। तर्हि प्रतियोगिता प्रारम्भं समय अल्पम् अस्ति। सर्वे सदस्याः वदिष्यन्ति, तत्पश्चात् विशिष्ट अतिथयः ये आगमिष्यन्ति वदिष्यन्ति। सर्वे आगमिष्यन्ति, अन्ते आगमिष्यन्ति। सुन्दरम्। अतः प्रतियोगिता मध्ये निर्णायक मण्डले भविष्यति उग्रनारायण झा महोदयः, द्वितीय पिण्टु महोदयः, अन्य मिथिलेश झा महोदय तु न भविष्यति, मध्ये मध्ये गमिष्यति। आप रहेंगे? मिथिलेश झा महोदय भविष्यति उद्घाटनं कृत्वा। द्वौ जनौ स्तः न तदेतत् समीचीनं। सुन्दरं सुन्दरं, कोऽपि चिन्ता न। इतःनन्तरम् अस्माकं मध्ये एकः अस्ति पात्रा महोदय। किं नाम अस्ति? आदरणीय डॉक्टर दीपांकर पात्रा महोदय। सः अपि व्याख्याता अस्ति, प्रोफेसर् अस्ति बंगाल मध्ये। मम निवेदनं, सः निर्णायक मण्डले भविष्यति। 30 अंक मध्ये अंक दातव्यं न, 30 अंक मध्ये अंक दातव्यं न। ये 10 अंक उच्चारणस्य मध्ये, 10 अंक प्रस्तुति मध्ये, 10 अंक विषय वस्तु। पात्रा महोदय अन्य सर्वे जानन्ति, उग्रनारायण जानन्ति न। समयः 4 निमेष, 4 मिनट, 4 मिनट समय भविष्यति। पिण्टु महोदय 4 मिनट मध्ये एव यदि कोऽपि दृष्ट्वा वदति तर्हि पिण्टु महोदय न कथिष्यति अभवत्। दृष्ट्वा अद् न वदनम्। अद्य कोऽपि दृष्ट्वा न वदिष्यति। वाक्यद्वयं वदतु, एकवाक्यं वदतु, पञ्चवाक्यं वदतु, परन्तु अहं वक्तुं शक्नोमि संस्कृतम् इति भावः। गोस्वामी तुलसीदासस्य उपरि वा रामचरितमानसस्य उपरि वदनम् इति अपि आवश्यकम्। कारणं न, वयं सर्वे जानीमः। अतएव अहं प्रारम्भं करोमि। सर्वे सदस्याः ये अनुपस्थिताः भविष्यन्ति, पुनः समय यदि भविष्यति तर्हि मिलिष्यति, अन्यथा न अपि मिलितुं शक्नोति। सर्वप्रथमम् अहम् आह्वानं करोमि प्रियतोष घोष महोदय। प्रियतोष घोष महोदय कलकत्तातः। नास्ति महोदय। नास्ति। अन्ते यदि समय शेषः भविष्यति तर्हि मिलिष्यति, अन्यथा न अपि मिलितुं शक्नोति। द्वितीय गंगाधर पांडे महाराष्ट्रतः। नास्ति महोदय। नास्ति। तृतीय श्वेता कुमारी कासगंज उत्तर प्रदेशतः। अस्ति महोदय। श्वेता कुमारी आगच्छतु, स्वविचारं प्रकटीकरोतु। एक निवेदनं, कोऽपि दृष्ट्वा न वदतु, दृष्ट्वा न वदनम्, उपरि मुखं कृत्वा स्वमेव वदनं।
उपरि मुखं कृत्वा वदनम्। नमो नमः महोदय। गोस्वामी तुलसीदासः हिन्दीसाहित्यस्य महान् कविः, साहित्यकारः, दार्शनिकः आसीत्। गोस्वामी तुलसीदासस्य पितुः नाम आत्मारामः एवं मातुः नाम हुल्सी आसीत्। पत्न्याः नाम रत्नावली बुद्धिमती वा आसीत्। तुलसीदासस्य बाल्यकालस्य नाम रामबोला आसीत्। तुलसीदासस्य बाल्यकालस्य नाम रामबोला आसीत्। एते महोदयाः गोस्वामी अभिनव वाल्मीकि इत्यादि उपाधिना अलङ्कृताः सन्ति। तुलसीदासस्य गुरुः नाम नरसिंहदास गोस्वामी। तुलसीदासस्य जन्म 1511 ईस्वीये उत्तरप्रदेश प्रान्तस्य कासगंज जनपदस्य सोरोक्षेत्रे अभवत्। केचित् विद्वांसः मन्यते यत् राजापुर जनपदे अभवत्। तुलसीदासस्य कृते एका कथा प्रसिद्धा आसीत् यत् एते महोदयाः 12 पर्यन्तं स्वमातुः उपरि मुखं कृत्वा वदतु। उपरि स्वजन्याः गर्भे आसीत्। यदा तुलसीदासस्य जन्म अभवत् तदा स्वस्य बालकः सदृशः। भवती दृष्ट्वा वदति किम्? नास्ति महोदय। सुन्दरम् अभवत्। पुनः न आगामी शिबिरे भवती स्वविचारं प्रकृति। प्रथम शिबिरम् अस्ति, चिन्ता न। श्वेता भवती सुन्दरं वदति न, चिन्ता न। रामबोलायाः गुरुः नरसिंहदास एव अस्य नाम गोस्वामी तुलसीदास अजगत्। गोस्वामी तुलसीदास रक्षतु न, समाप्तं, समय समाप्तं। सुन्दरम्। इतःनन्तरम् अस्माकं मध्ये निर्भय प्रताप मिश्रा। पुनः एकवारम् अनुरोधं करोमि न, अन्तर्जालीय द्वारेण समस्या भवति। गुरुदक्षिणारूपेण केवलम् एक अहम् अनुरोधं करोमि न, पञ्चवाक्यम् अल्पं वदतु, परन्तु स्वमेव वदनम्। प्रथम शिबिरम् अस्ति, द्वितीय शिबिरम् अस्ति, चिन्ता न करणीया। निरन्तरं शिबिरं भवति, शनैः ज्ञानं वर्धनं भविष्यति। अतएव आगच्छतु निर्भय प्रताप मिश्रा। एषा महोदय नास्ति महोदय। इतः पूर्वम् आसीत्, कोऽपि चिन्ता न। मनीषा राजपूत, कासगंज, उत्तर प्रदेश। अस्तु महोदय। जी नमो नमः महोदय। उपरि मुखं कृत्वा वदतु। गोस्वामी तुलसीदासस्य एक हिंदी साहित्यज्ञ आसीत्। अस्य पितुः नाम आत्माराम दुबे, माताश्च हुल्सी देवी आसीत्। तुलसीदास एकः जगत् प्रसिद्ध ग्रंथ रामचरितमानस आसीत्। अस्य तुलसीदासस्य जन्म
उत्तरप्रदेशस्य प्रान्ते बांदानगरे 1554 विक्रमी संवत्सरे अभवत्। तुलसीदासः अनेक ग्रंथ लिखन्ति। रामचरितमानस, गीतावली, कृष्ण गीतावली, दोहावली इत्यादि। सुंदरम सुंदरम न भवती प्रथम शिविरे अस्ति, चिंता न करणीया न शनैः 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 शनिलाभ। भवती सुंदरम् उक्तवती। प्रथम शिविरे आगत्य किंचित् वदति इति गौरवस्य विषयः न। मनीषा राजपूत महोदय अति सुंदरम्। इतः अनन्तरं श्रीकांत महोदय। अद्य न आगतवान् महोदय, किञ्चित् समस्या आगतवान्। ओ अच्छा। जया भारती BHU बनारस हिंदू विश्वविद्यालयस्य स्नातकोत्तर छात्रा जया भारती। सर्वेषां कृते नमो नमः। आधुनिको भव संस्कृत वद अभियानस्य अंतर्गते संत शिरोमणि गोस्वामी तुलसीदासस्य स्मृति अंतर्जालीय 10 दिवसात्मक अंतरराष्ट्रीय शिबिरं सम्यक् रूपेण चलति। अद्य समापन दिवसः अस्ति। अहम् एकं श्लोकं द्वारेण शिरोमणि कवि गोस्वामी तुलसीदासस्य उपरि गोस्वामी तुलसीदासः नमस्कारं कृत्वा तस्य उपरि किञ्चित् वक्तुम् इच्छामि। नाना पुराण निगमागम सम्मतं यद् रामायणे निगदितं क्वचिद् अन्यतो अपि स्वान्तः सुखाय तुलसी रघुनाथ गाथा भाषा निबन्धयति मंजुलमातनोति। गोस्वामी तुलसीदासः हिंदी साहित्यस्य एकः शिरोमणि कवि आसीत्। सः साहित्यकारः दार्शनिकः च अपि आसीत्। तस्य कृतयः अद्य अपि लोकप्रियाः सन्ति। तुलसीदासस्य जन्म उत्तरप्रदेशे चित्रकूट समीपे 1523 ईस्वी अभवत्। तस्य पितुः नाम आत्माराम दुबे च मातुः नाम तुलसी देवी आसीत्। तुलसीदासस्य बाल्यकालः अनेकेषु कष्टेषु व्यतीतः। तस्य मातुः यदा सः 12 वर्षीयः अस्ति, तस्य मातुः मृता। तस्य जन्मस्य उपरि अपि एकः कथा आसीत्। 12 माहे पर्यन्तं सः मातुः गर्भे आसीत्। सः जन्मसमये राम शब्द उच्चारणं कृत्वा यदा तस्य नाम अपि प्रारम्भिक नाम रामबोला अपि आसीत्। तस्य मुख्यतः जीवन काशीनगरे व्यतीत अभवतीत। तुलसीदासस्य स्वजीवनं काले रामभक्तो लीनं भूत्वा रामचरितमानस ग्रन्थः रचितवान्। रामचरितमानस एकः महाकाव्यम् अस्ति। यः महोदय रामस्य भक्तः आसीत्। एतत् अतिरिक्तं सः अनेकाः ग्रन्थान् लिखितवान्, यथा दोहावली, कवितावली, विनयपत्रिका, गीतावली च। तस्य रचना अतीव सुन्दराः सन्ति। धन्यवादः महोदय। सुंदरम, अति सुंदरम। किंचित चलदूरभाष मध्ये समस्या अस्ति, अहं जानामि। एषा सम्यक् रूपेण वदति, अहं जानामि। सुंदरम। इतः अनन्तरं पूनम देवी स्वामी। एकदम आगस्तु महोदय। पूनम देवी स्वामी कुतः अस्ति? कुत्र प्रदेशस्य नाम? दिल्ली नगरे। दिल्ली नगरतः अस्ति। सुन्दरं, वदतु। तुलसीदासस्य हिंदी साहित्य कवि
शिरोमणि आसीत्। तुलसीदासस्य महान् कविः आसीत्। तुलसीदासस्य पितुः नाम आत्माराम दुबे, माता हुलसी देवी च आसीत्। तुलसीदासस्य भक्तिकालस्य एकः महान् कविः आसीत्। तुलसीदासस्य अनेकानि ग्रन्थानि विरचति। यथा मतलब जैसे यथा गीतावली, रामचरितमानस, पार्वती मंगल, जानकी मंगल, विनय पत्रिका। येषु रामचरितमानस्य एकः महान् काव्य अस्ति। अस्मिन् रामस्य जीवनस्य विषयः वर्णनम् आसीत्। वर्णनम् अस्ति। तुलसीदासः रामः परमभक्त आसीत्। संपूर्ण जीवनं रामस्य सेवा तुलसीदासस्य राम मतलब उनमें समर्पिता आसीत्। तुलसीदासः इति। सुन्दरं सुन्दरं। प्रथम शिबिरे इति वदति अति गौरवस्य विषयः न। सुन्दरं। भवती तु प्रथम दिवसे कथयति अहं किमपि न वक्तुं शक्नोमि, हिन्दी द्वारेण वदति, परन्तु अद्य संस्कृत द्वारेण सरलरूपेण उक्तवती। अति सुन्दरं। निरन्तरम् आगच्छतु। प्रथम शिबिरम् अस्ति, लाभः मिलिष्यति। इतः अनन्तरं तारा विश्वकर्मा भोपालतः। नमो नमः महोदय। नमो नमः। नमो नमः। अहं तुलसीदासस्य उपरि वक्तुम् इच्छामि। तुलसीदासः उपरि किञ्चित् उपरि आगत्य न, उपरि आगत्य वदतु। उपरि अस्ति महोदय। सुन्दरं वदतु। तुलसीदासः हिंदी साहित्यस्य महान् शिरोमणि कवि आसीत्। तुलसीदासः जन्म उत्तर प्रदेशे काशीगंज नगरे 1589 विक्रमी संवत्सरे अभवत्। तस्य पिता नाम आत्माराम दुबे, माता च तुलसी देवी अस्ताम्। गोस्वामी तुलसीदासः भक्तिकालस्य महान् कवि आसीत्। अयं साधुभक्तः च रचनाकारः आसीत्। तुलसीदासः विरचितः अनेकानि ग्रन्थानि सन्ति। एषु ग्रन्थानि सन्ति यथा कृष्णावली, गीतावली, रामचरितमानस, पार्वती मंगल, जानकी मंगल इत्यादीनि। एषु ग्रन्थेषु रामचरितमानस जगत् प्रसिद्धः अस्ति। रामचरितमानसः महाकाव्य अस्ति। रामचरितमानस ग्रन्थे तुलसीदास गोस्वामी भगवत रामचंद्रस्य प्रति कर्म एवं जीवन परिचय रचितवान्। गोस्वामी तुलसीदासः बाल्यकाले अनेकानि कष्टानि व्यतीतः। गोस्वामी तुलसीदासः 12 वर्षीय अभवत् तदा तस्य माता मृता। तदनन्तरं तं पिता विधवागृहे त्यक्तवान्। तुलसीदासः संपूर्ण जीवनं भगवत रामचंद्र प्रति कृतवान्। तुलसीदासः शिक्षा काशीनगरे अत्यधिक अभवत्। शिक्षा प्राप्त समाप्त कृत्वा विद्वान् अभवत्।
धन्यवाद महोदय। जयतु संस्कृतं जयतु। सुन्दरं सुन्दरं, भवती अति सुन्दरं वदति, निरन्तरम् आगच्छति, तृतीय शिबिरतः अति सुन्दरं, निरन्तरम् आगच्छतु इति मम इच्छा। अति सुन्दरम्। इतः अनन्तरं डाक्टर् नलिनी शाह महोदया। नलिनी शाह महोदया। नमो नमः महोदय। नमो नमः। अहं गोस्वामी तुलसीदासस्य रामचरितस्य उपरि किञ्चित् वदामि। गोस्वामी तुलसीदासः हिंदी साहित्यस्य शिरोमणि कवि अस्ति। गोस्वामी तुलसीदासस्य जन्म 1950 वर्षे विक्रम संवत्ते राजापुर जनपदस्य चित्रकूट स्थाने आसीत्। तस्य पितुः नाम आत्माराम अस्ति। मातुः नाम तुलसीदेवी आसीत्। तुलसीदासस्य पत्याः नाम रत्नावली आसीत्। तुलसीदासस्य रामचरित ग्रन्थः अतीव प्रसिद्ध अस्ति, अतीव प्रचलित अस्ति। अतः अस्माकं भारतदेशे गृहे अयं रामचरित ग्रन्थः सर्वेषु गृहेषु भवति। अतः अस्माकं भारतदेशस्य लोके गृहे दरेकेषु बालकेषु सुसंस्काराः भवति। नमो नमः। सुन्दरं बहुत अति सुन्दरं भवती उक्तवती न, अति सम्यक्। एतेन प्रकारेण न शिबिरस्य प्रभावः। इतः अनन्तरं डाक्टर् प्रियङ्का उपाध्याय। पिण्टु महोदय। नमो नमः। गोस्वामी तुलसीदास स्मृति अंतर्जालीय परिमुखं कृत्वा 10 दिवसात्मक यः अस्मिन् सम्भाषण शिबिरे उपस्थिता सर्वेषां कृते नमो नमः। बहुकालपर्यन्तं मम इच्छा आसीत्, यतोहि अहं संस्कृतभाषायां वदिष्यामि, संस्कृतसम्भाषणं करिष्यामि, कक्षायामपि संस्कृतभाषायां पठिष्यामि, किन्तु मम इच्छा केवलम् इच्छा एव आसीत्। अहं संस्कृतसम्भाषण शिबिरे गन्तुं समर्थं न आसीत्। पारिवारिक समस्या कारणात् यदा सूचना प्राप्तं मह्यं संस्कृतसम्भाषण शिबिर ऑनलाइन अपि चलति, तदा अहम् अतीव प्रसन्ना अभवम्। शीघ्रमेव मया पञ्जीकरणं कृतवती। अस्मिन् शिबिरे 10 दिवसात्मक शिबिरे प्रथम दिवसतः मम परिचय, क्रियाज्ञानं, कर्ताज्ञानम्, अव्ययज्ञानं विभिन्न विषयान् अधिकृत्य कक्षा चालिता। गोस्वामी तुलसीदासस्य उपरि अपि विभिन्न विद्वानां चर्चा कृतम् अत्र। गोस्वामी तुलसीदासस्य उपरि अपि अहं किञ्चित् वदामि। गोस्वामी तुलसीदास जन्म एक ब्राह्मण परिवारे अभवत्। तस्य मातुः नाम हुल्सी, पितुः नाम आत्माराम दुबे। तुलसीदासस्य
बाल्यावस्थायाः नाम रामबोला आसीत्। तुलसीदासः रामभक्त्यां लीनभूत्वा अनेकः ग्रन्थः रचितम्। कवितावली, दोहावली, जानकी मंगल, गीतावली इत्यादि अनेकः ग्रन्थाः। गीतावली ग्रन्थे भरत रामस्य मिलनस्य चित्रणम् अस्ति वर्णितम्। दोहावली ग्रन्थे रामस्य चरित्रवर्णनं। जानकी मंगल ग्रन्थे राम सीता माता सीतायाः वर्णनम् अस्ति। गोस्वामी तुलसीदासेन यह कार्यं कृतं सर्वे जानन्ति। प्रतिदिवस एव चर्चा कृतम्। अन्ते अहं कथयितुम् इच्छामि। मुख्यरूपेण कार्यक्रमस्य संयोजक ओझा महोदय, पिंटू महोदय, उग्रनारायण झा महोदय, अनिल महोदय से विशेषरूपेण अहं धन्यवादं ज्ञापयामि। अन्ये सदस्यानाम् अपि अहं धन्यवादं ज्ञापयामि। एकः अनुरोधः न यदा अहं कक्षायां संस्कृतसम्भाषणे वदामि तदा अहं सङ्कोचम् अनुभवामि, किन्तु अस्मिन् शिबिरस्य पश्चात् सङ्कोचः किञ्चित् अल्पम् अभवत्। पूर्वे मम मने सङ्कोचम् आसीत्, वाक्यं शुद्धम् अस्ति अशुद्धम् अस्ति, किन्तु यः मम सङ्कोचः आसीत् सः समाप्तम् अभवत्। किञ्चित् प्रथम शिबिरम् अस्ति, सम्प्रति समाप्तं न, अग्रे शनैः समाप्तं भविष्यति। भवती निवेदनं निरन्तरम् आगच्छतु न, निरन्तरम् आगच्छतु। सम्प्रति भाषण प्रतियोगिता चलति न, भवती निरन्तरम् आगच्छतु। मम निवेदनं भवती निरन्तरं प्रति शिबिरे आगच्छतु, अधिकाधिक लाभः। धन्यवादः। अहम् अति प्रसन्न। डाक्टर् प्रियंका उपाध्याय आगत्य विचारं प्रकटीकृतवती। प्रथम शिबिरे अपि सुन्दरं वदति न, भयं दूरीकृत्वा वदति। अहम् अति प्रसन्न। इतः अनन्तरं तनुजा कुमारी। सर्वेषां कृते नमो नमः। अद्य गोस्वामी तुलसीदासस्य अंतर्राष्ट्रीय अंतर्जालीय शब्ददिवसात्मक समापन समारोह चलति। अहं गोस्वामी तुलसीदासस्य उपरि किञ्चित् वक्तुम् इच्छामि। गोस्वामी तुलसीदासः हिंदी साहित्य महान् कवि आसीत्। अस्य महोदयस्य जन्म चित्रकूट समीपे आसीत्। अस्य पितुः नाम आत्माराम दुबे, मातुश्च तुलसीदेवी आस्ताम्। अस्य बालकस्य जीवने अन्येषु कष्टेषु व्यतीतः। सः जन्मेषु एव राम शब्दस्य सर्वप्रथम वदतु। तस्मात् कारणात् राम बोला सर्वप्रथम नाम राम बोला अस्ति। गोस्वामी तुलसीदासः 12 वर्षीयः माता मृता। गोस्वामी तुलसीदासः काशीनगरे शिक्षण समाप्य महान् विद्वानः अभवत्। गोस्वामी तुलसीदासः आचार्य नरहरि महोदय अस्ति। गोस्वामी तुलसीदासः भार्या नाम रत्नावली आसीत्। सः जीवनः विवाह उपरि सुदृढ भवति। अकस्मात् रत्नावली स्वभ्राता पिता गृहं गच्छति। तुलसीदासः रत्नावली गृहं गत्वा रत्नावली तुलसी दृष्ट्वा
धिक्कारं करोति अपशब्दं वदतु तुलसीदासः कष्टः अभवत् रत्नावली गृहं त्यक्त्वा अस्य जीवनस्य रामभक्ति समर्पितवान् गोस्वामी तुलसीदासः कश्चिन् प्रसिद्धः ग्रन्थः अस्ति समय अभवत् सुन्दरं सुन्दरं सम्यक् अति सम्यक् भवती न सुन्दरम् उक्तवती प्रथम शिबिरम् अस्ति चिन्ता न करणीया न तनुजा पाटलिपुत्रतः अस्ति अति सुन्दरम् इतोपरम् एकवारम् अहं पुनः आह्वानं करोमि ये न उक्तवन्तः पूर्वं सुधीर गंगाधर पांडे प्रियतोष घोष अस्ति पिंटू महोदय नास्ति महोदय सुधीर गंगाधर पांडे आगतवान् महोदय वक्तुम् इच्छति सुधीर गंगाधर पांडे महोदय इच्छति दर्शनं करोति केवलम् त्यजतु न निर्भय प्रताप मिश्रा न महोदय नास्ति अच्छा तदनन्तरं सुन्दरम् इतोपरं तारा पांडे अस्ति आम् आम् महोदय अस्ति भवती शिबिरे कदापि न आगच्छति न केवलम् आगच्छति गच्छति वदतु स्वपरिचय ददातु पूर्वं परिचय अंधकारः अस्ति किम् अंधकारः अस्ति वदतु वदतु मम नाम तारा पांडे अस्ति मम स्नातकस्य छात्रा भाग एकः अस्ति कुत्रतः अस्ति कुतः अस्ति कुत्र गृहं कुत्र बिहार राज्ये बक्सर नगरे बक्सर नगरस्य अस्ति सुन्दरं वदतु गोस्वामी तुलसीदासस्य उपरि वदतु किञ्चित् अहं तुलसीदासस्य उपरि वदामि गोस्वामी तुलसीदासः हिंदी साहित्यस्य शिरोमणिः कविः आसीत् गोस्वामी तुलसीदासस्य जन्मः उत्तरप्रदेशस्य बांदा नगरे 1959 विक्रम संवत्सरे अभवत्। दृष्ट्वा न वदनम् उपरि मुखं कृत्वा वदतु। अस्य पितुः नाम आत्मा राम दुबे, मातुः आसीत् गोस्वामी तुलसीदासः। सुन्दरं तारा पांडे महोदया न भवती अग्रे शिबिरे अपि आगच्छतु, निरन्तरम् आगमिष्यति, स्थायीरूपेण भविष्यति, लाभः मिलिष्यति। यत् विचारं प्रकटीकृतवती प्रथम शिबिरे सुन्दरम् अस्ति। अहं प्रसन्नः न अहं प्रसन्नः। इतोपरं सौरभ शर्मा अस्ति शिबिर मध्ये तु अस्ति, किन्तु दृष्टिपटले मध्ये गतवान्। कोऽपि चिन्ता न। इतोपरं प्रदीप श्रीवास्तव महोदय। अस्तु महोदय। सर्वेषां कृते नमो नमः। अद्य गोस्वामी तुलसीदास स्मृतौ 10 दिवसात्मक संस्कृत संभाषण शिबिरस्य समापन समारोहः अस्ति। अस्मिन् अवसरे अहं गोस्वामी तुलसीदासस्य विषये वक्तुम् इच्छामि। गोस्वामी तुलसीदास महान कवि, साधु, भक्तः च आसीत्। तुलसीदासस्य जन्म उत्तर प्रदेशस्य कासगंज मण्डलस्य राजापुर ग्रामे संवत् 1589 तमे वर्षे अभवत्। तस्य पिता आत्माराम दुबे, मातुः च तुलसी देवी आसीत्।
तुलसीदासः काशी नगरे शिक्षणं समाप्य महान् विद्वान् अभवत्। रामचरित मानसः हिंदी साहित्यस्य सर्वश्रेष्ठ ग्रन्थः अस्ति। इदं ग्रन्थः तुलसीदास लिखितवान्। तुलसीदास महान् भक्त साधु च आसीत्। संपूर्णं जीवनं भगवान् रामस्य भक्तिं प्रति समर्पितवान्। सः स्वज्ञानेन आध्यात्मिकतायां च जनानां महतीं लाभं कृतवान्। तुलसीदासस्य जीवनकार्याणि च अद्य अपि जनान् प्रेरयन्ति। तुलसीदासस्य रचना अतीव सुन्दरः आत्मनिष्ठाः च सन्ति। सः जनेभ्यः प्रेम करुणा दया भक्ति इति सन्देशः ददाति। जय भारतम जय संस्कृतम। सुन्दरम्, अति सुन्दरम्। इदानन्तरम् उपासना आर्या पाटलिपुत्रतः पटना विश्वविद्यालयतः। सर्वेषां कृते नमो नमः। अद्य आधुनिको भव संस्कृतं वद अभियानस्य अन्तर्गते संत शिरोमणि गोस्वामी तुलसीदास स्मृति 10 दिवसात्मक अंतरराष्ट्रीय संस्कृत संभाषण शिबिरस्य समापन समारोह अस्ति। अस्मिन् अवसरे अहम् उपासना आर्या संस्कृत संभाषण प्रतियोगितायां गोस्वामी तुलसीदासस्य उपरि स्वविचारं प्रकटीकर्तुम् इच्छामि। संत शिरोमणि गोस्वामी तुलसीदासं को न जानाति। विश्व साहित्ये भारतीय संस्कृते सभ्यताया आधारभूतः अस्ति गोस्वामी तुलसीदासः। सर्वजनहिताय सर्वजनसुखाय अस्य संत शिरोमणि मूलमन्त्रं गोस्वामी तुलसीदासस्य स्वविषये स्वमेव कथयति। तुलसी एक दिन वे रहे मांगे मिले न चून, राम कृपा ऐसी भई लुचई दोनों जून। तुलसीदास भक्ति कालस्य श्रेष्ठ कवि, भक्त, सुधारक, लोकनायक, भारतीय साहित्यकारस्य उज्ज्वलतमः रत्नः अस्ति। वयं सत्यमेव कथितुं शक्नुमः यत् एषः महोदय आदर्श महात्मा प्रतिभासम्पन्नः अस्माकं कृते महाकवि च अस्ति। तुलसीदास स्वजीवन काले रामभक्तो लीनः भूत्वा अनेक ग्रन्थान् रचितवान्। अनेकेषु ग्रन्थेषु मध्ये रामचरितमानस न केवल हिंदी साहित्ये अपितु संपूर्ण भारतवर्षस्य समस्त वाङ्मयस्य सर्वोत्तम कृति अस्ति, अनुपम निधि च अस्ति। गोस्वामी तुलसीदासस्य जन्म 1589 विक्रम संवत् कासगंजे उत्तर प्रदेशे एकः सूर्यपारीय ब्राह्मण परिवारे अभवत्। परन्तु अनेके विद्वांसः मन्यते यत् अस्य महोदयस्य जन्म तु राजापुर जनपदस्य चित्रकूट स्थाने अभवत्। अस्य महोदयस्य जनकस्य नाम आत्माराम दुबे, माता च हुल्सी दुबे आसीत्। गोस्वामी तुलसीदासस्य जन्म विषये एका प्रचलिता कथा अस्ति यत् तुलसीदासस्य जन्म समये सः मातुः गर्भे 12 मासपर्यन्तम् आसीत्। यदा जन्म अभवत् तदा सः अति हृष्टपुष्ट बालकरूपेण दृष्टिगोचरम् अभवत्। तस्य मुखे जन्मतः दन्ता अपि आसन्। सः जन्मसमये एव रामशब्दस्य उच्चारणं कृतवान्। तस्मात् कारणात् प्रारम्भिक नाम रामबुल्ला आसीत्। अस्य महोदयस्य प्रारम्भिक शिक्षा तस्य गुरु नरहरिदासस्य आश्रमे अभवत्। अत्रैव एषः महोदय सनातन धर्म, संस्कृत व्याकरणं, हिंदू साहित्य, वेद दर्शन, वेदांग, ज्योतिष शास्त्र आदि ग्रन्थान् शिक्षा प्राप्तं कृतवान्। अस्य महोदयस्य काव्यभाषा क्षेत्रे अति महत्वपूर्णं योगदानम् अस्ति। भावपक्ष कलापक्ष उभयो विषयोपरि सम्यक् रूपेण विचारं प्रकटीकृतवान्। अतएव एषः महोदय भारत लोकनायक रूपेण प्रसिद्धो अस्ति। अस्य महोदयस्य काव्यस्य वर्णविषयः एकमात्र रामकथा अस्ति। अस्य रचनाया एकमात्र उद्देश्यं रामवत् आचरणीयं न तु रावणवत्।
हिन्दुजनानां मध्ये अटूट दृढता भवेत् इति गोस्वामी तुलसीदासस्य मूलभावना। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। सुन्दरं सुन्दरम्, अति सम्यक्। इतः अनन्तरं कासगंजतः वदिष्यति अदिति चोला। सर्वेषां कृते नमो नमः। अद्य संत शिरोमणि गोस्वामी तुलसीदास स्मृतौ अन्ताराष्ट्रिय 10-दिवसात्मक संस्कृत सम्भाषण शिबिरस्य समापन समारोहः अस्ति। अद्य अहं तुलसीदासस्य उपरि विचारं प्रस्तुतकर्तुम् इच्छामि। भारतीय संस्कृतेः साहित्यस्य च अनेकेषु अमूल्यनिधिषु अन्यतमः गोस्वामी तुलसीदासः अस्ति, यः सुबुद्ध्या सामर्थ्येन च अद्भुतानि कृतयः निर्मितवान्। अस्य जन्मः 1589 विक्रम संवते राजापुर जनपदस्य चित्रकूट स्थाने अभवत्, किन्तु अनेके विद्वांसः मन्यते यत् तस्य जन्मः तु कासगंज नगरे समीपे शूकर क्षेत्रे इति सोरो अभवत्। मुख्य विषयः अस्ति यत् सः भारते एव जातः, यस्य सर्वे भारतस्य निवासिनः कृते अत्यन्त गौरवस्य विषयः अस्ति। तुलसीदासस्य पिता आत्माराम दुबे, माता च हुल्सी देवी आसीत्। पुरुषस्य सफलतायां स्त्रियाः योगदानं भवति इति विश्वासः अस्ति। तुलसीदास जी इत्यस्य अद्वितीय प्रतिभायां तस्य पत्नी रत्नावली इत्यस्याः योगदानम् आसीत्, यस्याः जन्मभूमि कासगंजस्य समीपे बदरिया ग्रामः इति मन्यते। तुलसीदासस्य सर्वेषु कृतिषु श्री रामचरितमानसः सर्वाधिकं लोकप्रियः अस्ति। भक्तिमार्ग अनुगामिनां जनानां जीवनं न केवलं सफलं भवति, अपितु जनानां कृते सर्वदा स्मरति, अनुकरणं च भवति इति इतिहासः साक्षी अस्ति। किंवदन्त्यानुसारं श्री हनुमानजी इत्यस्य अपार कृपया तेन 1631 तमे वर्षे श्री रामचरितमानसस्य रचनाम् आरम्भं कृतवान्, लिखितवान् अपि। संवत् 1631 कहं कथा हरिपद धर सीसा। रामस्य शक्तिः सौन्दर्यं च वर्ण्यन् स पारिवारिक जीवनस्य आदर्शान्, सामाजिक जीवनस्य उत्तम नियमान् च रामचरितमानसेषु समावेश्य देशस्य मार्गदर्शनं कृतवान्। रामचरितमानसस्य राजा राम आदर्शः पुत्रः, भ्राता, पतिः, मित्रः अस्ति। तस्य सच्चरित्रवानः अस्ति। तान् स्मरणमात्रेण शान्तिः अनुभवति। पुरुषोत्तम रामस्य कथां सामान्यजनपर्यन्तं प्रसारयित्वा तुलसी अमरः अभवत्। अधुना श्रीरामस्य स्तुतिः कृतवान् समापनं कर्तुम् इच्छामि अहम्। रघुनन्दन दीन दयाल प्रभु, श्रीराम विजय भवतः भवतु। भवतः शिरसि मुकुटं शोभनं, कर्णं कुण्डलं मतिमन् भावन्। बाणैः दुष्टान् संहारयति, सर्वान् क्लेशान् निवारयति। गुणवान् महान् कृपालु प्रभु, राजा राम विजय भवतः भवतु। हे राम विजय भवतः भवतु। सिया राम विजय भवतः भवतु। धन्यवाद। अति सुन्दरम्। एषा अदिति प्रथम शिबिरे आगत्य एव प्रभावं प्रदर्शनं कृतवती। अति सुन्दरम् अदिति न। इतः अनन्तरं डॉक्टर लीना चौहान महोदया। सुन्दरम्। सर्वेभ्यो नमो नमः। महोदय, अदिति उपासना अद्य अस्माकं शिबिरे उपस्थिता। अहं किं कथयिष्यामि? अहं तु किञ्चिदपि न कथयिष्यामि, परन्तु अल्पं वदामि तुलसीदासस्य उपरि। अद्य आधुनिको भव संस्कृतं वत् अभियानस्य अन्तर्गते संत शिरोमणि
संत शिरोमणि गोस्वामी तुलसीदासः स्मृतौ अन्ताराष्ट्रिय अन्तर्जालीय सप्तदश दिवसात्मक शिबिरः चलति। अद्य समापन समारोहः अस्ति। अहं संत शिरोमणि गोस्वामी तुलसीदासस्य उपरि किञ्चित् विचारं प्रकटितुम् इच्छामि। संत शिरोमणि गोस्वामी तुलसीदासः हिंदी साहित्यस्य भक्तिकालस्य एकः महान् कवि, एक महान् साधु, एक महान् भक्तः आसीत्। हिंदी साहित्यस्य गोस्वामी तुलसीदासः हिंदी साहित्यस्य निर्मातृषु अन्यतमः अस्ति। महोदय तुलसीदासः जन्म 1589 संवत्सरे बांदानगरे अभवत्। तस्य मातुः नाम हुल्सी देवी, पितुः नाम आत्माराम दुबे च आसीत्। यदा तुलसीदासस्य 12 वर्षीय आसीत् तदा मातुः दिवङ्गता। तदनन्तरं तस्य तुलसीदास शिरोमणि काशीनगरे शिक्षणं समाप्य एक महान् विद्वांसः अभवत्। तुलसीदासस्य अनेकाः ग्रन्थाः लिखितवन्तः, येषु रामचरितमानस एक महत्वपूर्ण राम भक्ति उपरि सर्वोपरि ग्रन्थः, सर्वोत्कृष्ट ग्रन्थः। रामचरितमानस ग्रन्थः भगवत रामस्य भक्त उपरि समर्पितवान्। तुलसीदासस्य जीवनं कार्याणि न अद्यत्वे अपि जनान् प्रेरयन्ति। तुलसीदासः रचना रामचरितमानस अतीव मनोहारिणी, आत्मनिष्ठा च सन्ति। सः जनेभ्यः प्रेम, करुणा, दया, भक्ति इति सन्देशः ददाति। तुलसीदासस्य हिंदी साहित्यस्य भारतीय संस्कृतिं च समृद्धवान्। धन्यवाद महोदय। सुन्दर सुन्दर, भवती अपि सम्यक् वदति न, सुन्दररूपेण विचारं प्रकटीकृतवती। अहम् अति प्रसन्नः। इतोऽनन्तरं प्रेमलता कश्यप मथुरातः। आं महोदय, सर्वेषां कृते नमो नमः। अद्य गोस्वामी तुलसीदास स्मृति अंतर्जालीय 10 दिवसात्मक अंतर्राष्ट्रीय संस्कृत संभाषण शिबिरः चलति। अद्य अहं तुलसीदास उपरि किञ्चित् वक्तुम् इच्छामि। गोस्वामी तुलसीदासः हिंदी साहित्य महान् कवि, साहित्यकारः, दार्शनिकः च आसीत्। तुलसीदासः स्वजीवनकाले रामभक्तो लीनः भूत्वा अनेक ग्रन्थान् रचितवान्। तुलसीदासेन रचित रामचरितम् एकः पुरातन पौराणिक अति प्रसिद्ध ग्रन्थः अस्ति। रामचरितमानस एक महान् काव्य रूपेण विश्व प्रसिद्धम् अस्ति। विश्वेषु एषः ग्रन्थः अति लोकप्रिय सर्वश्रेष्ठ ग्रन्थेषु महत्वपूर्ण अस्ति। तुलसीदास महोदय रामचरितमानसस्य अतिरिक्त दोहावली, संस्कृत रामायणम् आदि रचना काव्यानां रचना कृतवान् अस्ति। तुलसीदासः ईश्वरस्य रामस्य अति महत्वपूर्ण भक्तः अनुयायी च अभवत्। अतएव एषः महोदय भारतस्य लोकनायक रूपेण प्रसिद्धो अस्ति। मूलरूपेण भक्तिपक्षतः अति महत्वपूर्णम्। अस्य जन्मः 1523 ईस्वी कासगंजे उत्तर प्रदेश एकः ब्राह्मण परिवारे अभवत्। परन्तु अनेके विद्वांस मन्यते यत् अस्य महोदयस्य जन्म तु राजापुर जनपदस्य चित्रकूट स्थाने अभवत्। तुलसीदासस्य महोदयस्य जनकस्य नाम आत्माराम दुबे
माता च हुल्सी दुवे आसीत् भार्याणां रत्नावली गुरुवे नाम नरहरिदासः। तुलसीदासस्य माता एका आध्यात्मिक महिला गृहिणी च आसीत्। तुलसीदासस्य जन्म विषये एका कथा प्रचलिता अस्ति यत् तुलसीदासस्य जन्मसमये सा मातुः गर्भे 12 मासपर्यन्तम् आसीत्। तुलसीदासस्य यदा जन्म अभवत् तदा सा अति हष्टपुष्ट बालकरूपेण दृष्टिगोचर अभवत्। तस्य मुखे जन्मतः दन्ता अपि आसन्। सः जन्मसमये एव राम शब्दस्य उच्चारणं कृतवान्। तस्मात् कारणात् प्रारम्भिक नामः रामबोला अभवत्। अस्य महोदयस्य प्रारम्भिक शिक्षा तस्य गुरु नरहरिदासस्य आश्रमे अभवत्। अत्रैव एषा महोदया सनातन धर्म, संस्कृत, व्याकरण, हिंदू साहित्य, वेद दर्शन, वेदांग, ज्योतिष शास्त्र आदि ग्रंथानां शिक्षा प्राप्त कृतवान्। अस्य महोदयस्य काव्य भाषा क्षेत्रे अति महत्वपूर्ण योगदानम् अस्ति। अग्रे अहं वदामि महोदय। भावपक्षे महोदय सुन्दरं महोदय। भवती अपि सुन्दरम् उक्तवती, अहम् अति प्रसन्नः न। भवती अपि निरन्तरम् आगच्छति, उपासना अपि आगच्छति न, सर्वे सुन्दरम् उक्तवती। इतः अनन्तरं पिण्टु महोदय अन्य कोऽपि अस्ति? अस्माकं प्रधान शिक्षक महोदय आगतवान्, अन्य अतिथयः आगतवन्तः। सदस्य एव वक्तुम् इच्छति, शिबिरस्य सदस्याः प्रतियोगिता मध्ये कोऽपि अस्ति शेषः? आम् महोदय, विजेन्द्र सिंह महोदय अस्ति। जितेन्द्र सिंह महोदय। विजेन्द्र सिंह इति सौभाग्यः। प्रधान संरक्षक महोदय आगतवान्। केवलम् एकं द्वे अस्ति, तत्पश्चात् विशिष्ट अतिथिनां विचारं भविष्यति। विजेन्द्र सिंह महोदय। नमः महोदय। अद्य तुलसीदासस्य 10 दिवसात्मक अंतर्राष्ट्रीय संस्कृत शिविर समापन समारोह अस्ति। संत शिरोमणि तुलसीदासस्य जन्म उत्तर प्रदेश नगरे समीपे अभवत्। तस्य जन्म 23 वर्ष में तस्य जनकस्य नाम रमाकान्त दुबे, मातु तुलसी देवी अभवत् अस्ति। क्षम्यताम्। तस्य गुरु नरोत्तम दास अस्ति। शिरोमणि संत तुलसीदास हिंदी साहित्य विख्यात प्रसिद्ध कवि अभवत्। कृति रामचरितमानस, जानकी गीतावली, जानकीवली, विनय पत्रिका अभवत्। तस्य समाज सुधारक योगदानम् अभवत्। समाजस्य निर्देशं करुणा दया क्षमा निर्देशं दत्तवान्। भवान् जयतु संस्कृतं जयतु भारतम् अभवत्। सुन्दरं। भवान् अपि सम्यक् उक्तवान्। निरन्तरम् आगच्छति भवान् अपि शिबिरे। इतःनन्तरं पिण्टु महोदय, शिबिरसदस्याः कोऽपि सन्ति शेषः? सौरभ शर्मा महोदय, भवान् इच्छति तर्हि शीघ्रम् आगच्छन्तु।
अस्तु महोदय, सर्वे भवन्तः प्रत्यय महोदय। अति सुंदरम अहम अति प्रसन्नः। सर्वे शिविर सदस्याः गोस्वामी तुलसीदास स्मृतौ संस्कृत संभाषण शिविरे भागं गृहीतवत्यः। विचारम अपि सुंदरम, निर्णायक मंडलः अपि निर्णयं करिष्यन्ति। सर्वे सदस्याः पलायनं मा कुर्वन्तु इति अस्माकं सौभाग्यः। अस्य अभियानस्य प्रधान संरक्षकः डॉक्टर अनिल सिंह महोदय अस्माकं मध्ये सन्ति। अन्य ये विशिष्ट अतिथयः सन्ति, सर्वे सन्ति अस्माकं मध्ये। अहं जानामि न एच.के. सिंह महोदय अपि अस्माकं मध्ये अस्ति, अनिल चौबे महोदय अपि अस्ति, धर्मेन्द्रपति त्रिपाठी महोदय अपि अस्माकं मध्ये सन्ति। सर्वे विशिष्ट अतिथयः मम मित्राणि सर्वे सन्ति। अहम् अति सौभाग्यशाली अस्मि यत् शिविर सदस्यानां कृते संबोधनस्य कृते विशिष्ट अतिथयः आगन्तु न अस्माकं मध्ये सन्ति। अतएव शिविर सदस्याः भवन्तः ध्यानं दत्त्वा विशिष्ट अतिथ्यानां वचनं शृण्वन्तु। सर्वप्रथम अहम् अस्य कार्यक्रमस्य उद्घाटनकर्ता रूपेण उपस्थिताः सन्ति डॉक्टर अनिल कुमार सिंह महोदयः। एषः महोदयः तु उत्तर प्रदेश सर्वकारे विशेष सचिव रूपेण गृह विभागे अस्ति। अहं हृदयेन आह्वानं करोमि, आगत्य उद्घाटन विचारम् उद्बोधनं प्रस्तुतीकरोतु। स्वागतम्। ओम चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ओम रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। अत्र समुपस्थितास्माकं मित्रवर्यः मुकेश ओझा महाभागः, अनिल चौबे महोदय, धर्मेन्द्र त्रिपाठी महाभागः, मिथिलेश महाभागः, अन्ये सर्वे संस्कृतानुरागिणः विद्वांसः आचार्यश्च। अस्माकं कृते अतीव हर्षविषयः यत् अस्माकं निरन्तरं सप्तदशशिबिरमिदं सम्यक् रूपेण अद्य समापनं प्रति गच्छति। अत्र संस्कृतज्ञानं सर्वैः सम्यक् रूपेण प्राप्तम्, अभ्यासः च कृतः। पुनश्च सर्वोपरि उपलब्धिरस्ति यत् अस्मिन् शिबिरे संत शिरोमणि तुलसीदासस्य स्मृतौ तेन रचितं रामचरितमानसादिकं सम्यक् रूपेण विवेचनं कृतम्। अस्माकं भारतस्य आदर्शभूतः भगवान श्री रामचंद्र एव अस्ति। तस्य जीवनचरितमेव अस्माकं जीवनस्य कृते आदर्शस्वरूपः। तदाधृत्य एव वयं स्वकीयजीवने सर्वं कार्यं कुर्मः। अतः रामचरितस्य महत्ता अस्माकं कृते सर्वाधिकं वर्तते। रामचरितमानसे तुलसीदासेन सम्यक् रूपेण सरल भाषायां लोक भाषायाम् अस्माकं कृते संपूर्ण रामचरितम् उपस्थापितं। तथा च रामचरितमानस्य प्रामाणिकता स्वयं महादेवेन सिद्धं कृतं। कथ्यते यत् रामचरितमानस्य लेखनानन्तरं तुलसीदासस्य ख्यातिं श्रुत्वा सर्वे काशीवासी पंडिताः ईर्ष्यां प्राप्तवन्तः। ते रामचरितमानसं स्वीकर्तुं नैव सन्नद्धा आसन्। रामचरितमानसं भगवान् विश्वनाथमन्नपूर्णां च सम्मुखे तेषां श्रवणं कारितं। पुनश्च रामचरितमानसस्य प्रामाणिकता कृते रामचरितमानसं विश्वनाथ मंदिरे रक्षितं। तत्र रात्रौ महादेवेन तस्मिन् हस्ताक्षरं कृतं। तथा च सत्यं शिवं सुन्दरम् इति लिखितम्। अनेन महादेवेन स्वयं प्रमाणितं कृतं। तथा रामचरितमानसस्य सत्यता शिवता सुन्दरता विषये प्रमाणपत्रं दत्तवान्।
रामचरितमानसस्य प्रत्येक पंक्ति मंत्र भूता अस्ति, मंत्र शक्ति महादेवेन प्रदत्तम अस्ति। अतः रामचरितमानसस्य प्रत्येक दोहा चौपाई सोरठा इत्यादि सर्वं मंत्र रूप अस्ति। तस्य कार्यं साक्षात् फलदायी भवति। अतः एव रामचरितमानसस्य लोके ईदृशी प्रतिष्ठा वर्तते, ईदृशी लोकप्रियता वर्तते। तथा च संपूर्णे भारते रामचरितमानसस्य पाठः समादरेण क्रियते। वयमपि रामचरितमानसस्य प्रतिदिनं पाठं कृत्वा अस्य प्रभावः स्वकीये जीवने द्रष्टुं शक्नुमः। अस्य प्रभावविषये नास्ति किंचित् संशयः। अस्य मंत्रशक्तिः सर्वविदितं वर्तते। अधुना अस्मिन् काले सर्वाधिकं प्रसिद्धं सर्वाधिकं लोकप्रियं पुस्तकं रामचरितमानसम् एव अस्ति। अत एव रामचरितमानसं राष्ट्रीयग्रन्थघोषणार्थम् अपि प्रयत्नः जनैः क्रियते। भविष्यत्काले संभवः अस्ति यत् रामचरितमानसः राष्ट्रीयग्रन्थरूपेण प्रतिष्ठितः भविष्यति। अतः अस्माकं कृते अवसरः अयम् अतीव लाभप्रदः। वयं सम्यक् रूपेण रामचरितमानसस्य अनुशीलनं प्रतिदिनं यदि करिष्यामः, स्वकीयजीवने च अस्य शिक्षां धारयिष्यामः, तर्हि अस्माकं कल्याणः तथा च सर्वेषां कल्याणः निश्चितं वर्तते। वयम् अस्य अवसरे दृढसंकल्पो भूत्वा रामचरितमानसस्य शिक्षाणां स्वकीये जीवने अङ्गीकरणाय तस्य पालनाय सन्नद्धा भविष्यामः। तथा च इतः परं रामचरितमानसं स्वकीये जीवने निश्चित रूपेण सम्मिलितं करिष्यामः। प्रतिदिनं पूजा समये प्रातः काले रामचरितमानसस्य किंचित् चयनित पंक्तीनां पाठनम् आवश्यकम्। अत्र सर्वविध ज्ञानं वर्तते। अद्य अस्माकं संस्कृतशिबिरस्य सम्पूर्णता दिवसः अपि अस्ति, यत् अस्माकं भारतीय परम्परायां दीक्षांत समारोहरूपेण कार्यक्रमः इदं समाद्रियते। अतः दीक्षान्तोपदेशः अस्माकं कृते अवश्यमेव ग्रहणीयं पालनीयं च, यस्मिन् सम्पूर्ण ज्ञानस्य सारभूतः सन्देशः अस्ति। वेदम् अनुच्य आचार्यो अन्त्यवासनम् अनुशासति। सर्वेषां कृते सन्देशोऽयं सम्यक् रूपेण सर्वे शृण्वन्तु। सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमद, आचार्याय प्रियं धनम् आहृत्य प्रजातन्तुं मा व्यवच्छेदसि। सत्यात् न प्रमदितव्यं, धर्मात् न प्रमदितव्यं, कुशलात् न प्रमदितव्यं, भूत्यै न प्रमदितव्यं, स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यं, देवपितृ कार्याभ्यां न प्रमदितव्यं, मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, अतिथि देवो भव। यानि अवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि। यानि अस्माकं सुचरितानि तानि त्वया उपास्यानि न इतराणि। ये के च अस्मत् श्रेयांसो ब्राह्मणा तेषां त्वया आसनेन प्रश्वसितव्यम्। श्रद्धयादेयम् अश्रद्धयादेयम्, श्रियादेयम् ह्रियादेयम्, भियादेयम् संविदादेयम्। अथ यदि ते कर्म विचिकित्सा वा वृत्ति विचिकित्सा वा स्यात्, ये तत्र ब्राह्मणाः समदर्शिनः युक्ताः आयुक्ताः अलुक्षाः धर्मकामाः स्युः, यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथा।
एष आदेश एष उपदेश एष वेदोपनिषद एतद् अनुशासनम् एवं उपासितव्यम् एवं चैतद् उपास्यम्। धन्यवादः। जयतु संस्कृतं जयतु भारतम्। अति सुंदरम। अद्य भवान् सम्यक् रूपेण विचारं प्रकटीकृतवान्। मूल रूपेण भवान् कथितवान् राष्ट्रीय ग्रंथ भवेत् न रामचरितमानसम् इति सर्वे इच्छा सन्ति घोषितं भवेत् एकस्मिन् दिवसे अवश्यमेव भविष्यति। संदेश रूपेण भवान् स्पष्टं कृतवान् सत्यं वद धर्मं चर स्वाध्यात्मा प्रमितव्यं धर्मात्मा प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव यानि अनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि। विस्तृत रूपेण भवान् न विचारं प्रकटीकृतवान्। शिविर सदस्यानां कृते दीक्षांत समारोहस्य उपरि इति विचारं प्राचीन काले प्रकटीभवति स्म। अति सुन्दरम्। अहम् अति प्रसन्नः। भवतः विचारः सर्वे सदस्याः अवश्यमेव ग्रहणं करिष्यन्ति। इतःनन्तरम् अस्माकं मध्ये डॉक्टर अनिल कुमार सिंह महोदय एकं गीतं प्रस्तुतीकरिष्यति। तत्पश्चात् मम मित्रस्य धर्मेन्द्रपति त्रिपाठी महोदयस्य विचारं भविष्यति। अन्य अपि करिष्यति एकं गीतं। कारणं निरन्तरं अत्र भाषणं चलति। विशिष्ट अतिथिरूपेण अस्माकं मध्ये अस्ति अनिल कुमार चौबे महोदय। मिथिलेश झा महोदय विचारं प्रकटीकृतवान्। अनिल कुमार चौबे महोदय बक्सरिया महोदय एकं गीतद्वारेण विचारं प्रकटीकृतवान्। नमस्कार। क्षम्यतां मम कृते। नमो नमः। नमो नमः। नमो नमः। अद्य तु शिविर समापन समारोह अस्ति। शिबिरं तु चलिष्यति एव। तर्हि ये संस्कृतानुरागिणः सन्ति तेषां कृते आह्वानम् अस्ति गीतमाध्यमेन कि सुन्दरां संस्कृतं शिबिरं चलति मम मानवसति शिबिरे तुरागिनः मम मानवसति शिबिरे अनुरागिनः अस्ति सुरम्या मनोहारिणी अस्ति सुरम्या मनोहारिणी मम मानवसति शिबिरे तुरागिनः आवश्यकति भारत भूमि आवश्यकति भारत भूमि मम मानवसति शिबिरे तुरागिनः। तर्हि मनसा वचसा कर्मणा संस्कृतं वदन्तु। अत्र वदन्तु तत्र वदन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं रे वदन्तु गृहे सदा संस्कृतं रे वदन्तु जयतु जयतु संस्कृतं हि सम्यम् जयतु जयतु संस्कृते हि सम्यम् दश दिवसेषु
वदन्तु रे अनुरागिणः मम मानवसति संकृते तुरागिणः सम्भाषणमत्र कुर्वन्तु भीतिं त्यजन्तु सम्भाषणमत्र कुर्वन्तु भीतिं त्यजन्तु मम मानवसति संस्कृते तुरागिणः सुन्दरम संस्कृतम शिविरम चलति मम मानवसति शिविरे तुरागिणः मम मानवसति शिविरे तुरागिणः। जयतु भारतम जयतु संस्कृतम। सुंदरम सुंदरम अति सुंदरम न वातावरण संस्कृतमय अभवत्। इतः अनन्तरं धर्मेन्द्रपति त्रिपाठी महोदय मम मित्रं भवान् अपि मुख्य अतिथिरूपेण आगत्य विचारं प्रकटीकरोतु। मिथिलेश झा महोदय अस्ति न? मिथिलेश झा महोदय गतवान्? गतवान्, कोऽपि चिन्ता न। धर्मेन्द्रपति त्रिपाठी महोदय। सर्वेषां कृते नमो नमः। सर्वप्रथमं तु अहं खेदः ज्ञापयामि यत् अद्य वित्तमन्त्री महोदयस्य समीक्षा उपवेशनस्य कृते सूचनां संकलनं करणीयम् आसीत्। एतत् कारणेन अहं किञ्चित् विलम्बेन शिविरे प्रतिभागितवान्। अद्य संत शिरोमणि गोस्वामी तुलसीदास स्मृतौ अंतर्जालीय माध्यमेन 10 दिवसात्मक संस्कृत संभाषण शिविरे वयं सर्वे मित्रवर्याः सर्वे संस्कृतानुरागिणश्च प्रतिभागयामः इति अत्यन्तः हर्षस्य विषयः। अद्य तु शिबिरस्य वर्तमान शिबिरस्य अन्तिम दिवसः, अतएव अहम् मम अन्तःकरणस्य किञ्चित् अनुभूतिं वक्तुम् इच्छामि अल्पसमये। कारणं यत् अन्ये अपि संस्कृतानुरागिणः सन्ति ये वक्तुम् इच्छन्ति। संस्कृत भारतस्य शास्त्रीय भाषा वर्तते। ज्ञान विज्ञानस्य भाषा संस्कृतम्। संस्कृताध्ययनस्य उपयोगिता सर्वकालिकी। कथमपि अस्ति, संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः। वर्तमान काले अपि संस्कृतस्य उपयोगिता वर्ततेव। संघ लोक सेवा आयोगे, राज्य लोक सेवा आयोगे, आयोगे प्रतियोगी परीक्षायां संस्कृत विषयस्य चयनं कृत्वा प्रयासं करणीयम्। किन्तु प्रतियोगी परीक्षायां साफल्यं प्राप्तुं सामान्य ज्ञानस्य, आङ्ग्लभाषायां यत् जनरल स्टडीज इति कथ्यते,
प्रतिदिनस्य स्वराष्ट्रे विश्वपर्यन्तं वा यत् घटनाः घटिताः जाताः तस्याः एतस्याः ज्ञानम् अपि आवश्यकम्। नास्ति किञ्चित् असम्भवं, किन्तु श्रमसाध्यमिदम्। But there is no shortcut. You have to prepare yourself on the basis of perfection. You have to work harder and harder. संस्कृत अध्ययनस्य क्षेत्रे अध्यापन क्षेत्रे अपि संस्कृतस्य उपयोगिता वर्तते। जे संस्कृतानुरागिणः जे भ्रातरः भगिन्याश्च अध्यापन क्षेत्रे अभिरुचिं रक्षन्ति ते अस्मिन् क्षेत्रे अपि प्रचुरम् अवसरम् अस्ति। अहं वक्तुम् इच्छामि यत् विषयस्य ज्ञानं विशद ज्ञानम् अत्यावश्यकम्। अद्य तु वर्तमान शिबिरस्य अन्तिम दिवसः। शिबिर सदस्याः संघ लोक सेवा आयोगे राज्य लोक सेवा आयोगे संस्कृत माध्यमेन प्रतियोगी परीक्षायां प्रयासं कर्तुम् इच्छन्ति इति अवगम्य अहं प्रसन्नोऽस्मि। कारणं यत् ये मम कनिष्ठ भ्रातरः भगिन्यः अस्मिन् क्षेत्रे कार्यं कर्तुम् इच्छन्ति ते साफल्यं प्राप्नुवन्ति, किन्तु एतस्य कृते श्रम अधिकं अधिकश्रमं कर्तुं करणीयम्। अधिकं श्रमं करणीयम्। अहं तु शनैः वदामि, कारणं यत् अभ्यासरहितो भूत्वा अहं संस्कृतात् दूरितः जातः। किन्तु अहम् अनिल सिंह महोदयस्य, मुकेश ओझा महोदयस्य, अनिल जोगे महोदयस्य प्रति धन्यवादं ज्ञापयामि यत् मम मित्रवर्याः एतस्य कृते मम प्रेरणां दत्तवन्तः। जयतु भारतं, जयतु संस्कृतम्। सुंदरम भवान अति सम्यक् दुरंतो एक्सप्रेस भवतु। शनै भविष्यति, शनै भवान् अपि भवतु, है न। आगामी वासरे अनिल चौबे महोदय अपि भाषणं दास्यति।
तर्हि सुन्दरं न कथनं भवति अपि करणीयं सुन्दरम् अभ्यास रहितो भूत्वा एतादृश सुन्दरं न धन्वन्तरि पाठी महोदय अति सुन्दरम् उक्तवान् न अहम् अति प्रसन्नः शनैः शनैः वदति परन्तु हृदयेन चिन्तनं कृत्वा सम्यक् रूपेण विचारं भवान् व्यक्तं कृतवान् अति प्रसन्नः इतः अनन्तरम् अपि अस्माकं मध्ये शैलेन्द्र सिन्हा प्रोफेसर् HK सिंह महेश मिश्रः अपि अस्ति अतएव अहं कथयामि अल्पसमये एव विचारं न व्यक्तं करणीयं शैलेन्द्र सिन्हा महोदय अस्ति अस्माकं मध्ये पिंटू महोदय न महोदय नास्ति गतवान् सः अच्छा इतः अनन्तरं HK सिंह प्रोफेसर् HK सिंह महोदय मम अनुरोधम् अल्पसमये एव विचारं प्रकटीकरणीयं भवान् तु निरन्तरम् आगत्य उत्साहवर्धनं न कुर्वन्ति शिरसदस्यानां कृते इति अस्माकं कृते गौरवस्य विषयः एषः महोदयः BD कॉलेज मध्ये पाटलिपुत्रस्य पाली विभागाध्यक्ष इति अस्माकं कृते गौरवस्य विषयः सर्वेभ्यो नमो नमः अद्य अहं राम स्तुतिमात्रं प्रस्तुतिं करोतुम् इच्छामि संक्षेपेण ओम आपदां पहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीरामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताया पते नमः लोकाभिरामं रणरंगधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तम श्री रामचंद्रम शरणं प्रपद्ये धन्यवाद सुन्दरं सुन्दरम् इतः महेश मिश्र महोदय वरिष्ठ पत्रकारः साहित्यकारः च अस्ति महेश मिश्र महोदय तो अस्ति महोदय महेश मिश्र दृष्टिपटले तो अस्ति आदरणीय महेश मिश्र महोदय स्वागतम ध्वनि नागस्त महोदय उद्घाटनं करोतु कृपया ध्वनि नागस्त महोदय आम सर्वेषां नमो नमः नमो नमः स्वागतम नमो नमः वर्णानां संज्ञानां रसानां छन्दसामपि मंगलानां च कर्तारौ वाणी वन्दे विनायकौ गोस्वामी तुलसीदास कृत श्री रामचरितमानस का ये प्रथम श्लोक आराधना के रूप में निश्चित है कि ये संस्कृत शिविर विशेषकर गोस्वामी तुलसीदास को लेकर जो है जो अभी इसलिए और प्रासंगिक हो जाता है कि अभी श्री रामचंद्र पर जो शिविर चला और राम मंदिर का उद्घाटन हुआ उसी के परिप्रेक्ष्य में ये सर्वत्र संस्कृतम आधुनिकोभव का जो शिविर तुलसीदास पर है संपूर्ण रामायण जब उनकी रामचरितमानस पढ़ी जाती है तो शिक्षाप्रद ज्ञानप्रद तमाम बातें उभर कर आती हैं लोक न्याय की बात हो चाहे उद्विज प्रसंगों की बात हो पर्यावरण की बात हो तमाम चीजें श्री रामचरितमानस के माध्यम से जनजीवन में लोग सीखते हैं और बहुत कुछ समाज के द्वारा संचालित होता है उसको पढ़कर और अध्यात्म और ज्ञान विज्ञान के साथ साथ भक्तिमय काव्य भी महाकाव्य भी रामचरितमानस है। वैसे तो किष्किंधा कांड में दामिन दमक राहन घनमाई खड़के प्रीत जता तिनाई ऐसे तमाम शिक्षाप्रद चौपाइयां हैं लेकिन जब राम और रावण का युद्ध होता है विभीषण कहता है कि आप रथविहीन हैं तब जब राम उपदेश देते हैं तुलसीदास के जो उनसे कहलवाते हैं कि सौरभ धीरज तेहि रथ चाका सत्यशील दृढ़ ध्वजा पताका बल विवेक दम परित घोरे क्षमा कृपा समतारस जोरे इस तरीके से जो 8-10 चौपाइयां बताते हैं कि इस तरीके से जो दशरथ जिनके पास में हैं वही विजयी होंगे। इस तरीके से तमाम शिक्षाप्रद ज्ञानप्रद बातें हैं।
आधुनिकोपब अभियान ने जो संस्कृतम पद अभियान ने ये परंपरा चलाई है, इसके माध्यम से हम तमाम महापुरुषों को जानते हैं, नई पीढ़ी के लोग भी, और संस्कृत में बोलते हैं, सीखते हैं। और तमाम चीजें जो अभी डॉक्टर मुकेश ओझा जी हैं, पिंटू कुमार जी हैं, अनिल जी हैं, या अभी त्रिपाठी जी बोल रहे थे, इस तरीके से लगता है कि हमने जो चीजें सीखी नहीं है, ध्यान नहीं गया, उन चीजों को भी हम शिविर के माध्यम से सीखते हैं। ये इस शिविर की महत्ता है। हम एक बार पुनः जयतु भारतम जयतु संस्कृतम करके सभी को नमस्कार करते हैं, सभी को सर्वेषां नमो नमः। अस्य अभियानस्य मध्ये एकः कलकत्तातः संस्कृत प्रोफेसर् अस्ति, पात्रा महोदय। पूर्णनाम किम् अस्ति पिंटू महोदय? डॉक्टर दीपांकर पात्रा महोदय। सः निर्णायक मंडले अपि आसीत्, प्रोफेसर् अस्ति संस्कृत विभागस्य। अहं केवलं सन्देशरूपेण किञ्चित् इच्छामि, भवान् अपि विचारं प्रकटीकरोतु अल्पसमये एव। प्रोफेसर् पात्रा महोदय कलकत्तातः। सर्वेषां कृते नमो नमः। सम्मानवर्य मुकेश झा महाभागा, अन्ये सर्वे आधिकारिकवर्गाः, संचालक पिंटू महाभागा, उपस्थित सर्वे भ्रातर भगिन्यश्च, सर्वेषां कृते यथायोग्यं श्रद्धा ज्ञापयामि। अत्र 10 दिवसीय संस्कृत सम्भाषण शिबिरे अहमपि एक छात्रा अस्ति, किन्तु गौरवस्य विषय आचार्य मुकेश झा महाभागा, अहम अद्य विचारक स्थाने उपविशामि। एतत् विषये अहम संस्कृत भाषायां प्रति कथोपकथन विषये प्रति द्विधा भवति। पूर्वे 10 दिवसीय शिक्षा शिविरे अंशग्रहणात् अहम बहव संकीर्णता दूरीभूता। एष मम प्राप्ति। सर्वेषां कृते मम सुंदर, अति सुंदर। न भवान् विचारं प्रकटीकृतवान्। शिबिरे अपि निरन्तरम् आगच्छति। संस्कृतवदनस्य कृते अपि एषः महोदयः आगत्य संस्कृतवदनस्य कृते प्रयासं करोति, गौरवस्य विषयः इति। सौभाग्यः अस्मिन् शिबिरे अनेके विश्वविद्यालयः विभागाध्यक्षाः, संस्कृत विभागाध्यक्षाः वा महाविद्यालयस्य विभागाध्यक्षाः सन्ति इति शिबिरसदस्यानां कृते अपि लाभं मिलति। ते अपि ज्ञानं प्राप्तं कुर्वन्ति। डॉक्टर प्रियंका उपाध्याय महोदय अपि अस्ति, डॉक्टर किरण प्रकाश महोदय अपि अस्ति, अन्ये अपि सन्ति। समयाभावात् कारणात् उग्रनारायण झा महोदय अपि सुन्दरम् उक्तवान्, समय नास्ति, अतएव अहम् आह्वानं न करोमि। अतएव एकं गीतम् अनिल सिंह महोदयस्य भविष्यति, तत्पश्चात् पिंटू महोदयस्य धन्यवाद ज्ञापनम्। लीना चौहान नास्ति न? अस्ति अस्ति महोदय, अस्ति महोदय। अच्छा अच्छा, ठीक, सुन्दरम्। अनिल सिंह महोदयस्य गीतं, तत्पश्चात् पिंटू महोदयस्य किञ्चित् विचारं, तत्पश्चात् धन्यवाद ज्ञापनम्।
रामचरितमानसस्य पंक्तीनां किञ्चित् चयनितपङ्क्तीनां पाठः क्रियते मया। श्रूयन्तां सर्वे प्रिय संस्कृतानुरागिणः। एक अनुरोध है, सर्वे सदस्य भवन्तु अंतिम समय तक पर्यंतम। भाववश्य भगवान् सुख निधान करुणा भवन तजि ममता मदमान भजिए सदा सीतारमन। जप तप मक शम दम व्रत दाना विरति विवेक योग विज्ञाना सब कर फल रघुपति पद प्रेमा ते बिनु को न पावई क्षेमा। स्वार्थ साच जीव कह येहा मन क्रम बचन राम पद नेहा। सोई पावन सोई सुभग शरीरा जो तनु पाई भजिए रघुवीरा। उमा जे राम चरण रत विगत काम मद क्रोध निज प्रभु मैं देखहि जगत के संग करहि विरोध। ईश्वर अंश जीव अविनाशी चेतन अमल सहज सुख राशि। सो माया वश भयउ गोसाई बंध्यो कीर मरकट की नाई। जड़ चेतन ही ग्रंथि पर गई यद्यपि मृषा छूटत कठिनई। सो अस्मिति वृत्ति अखंडा दीप शिखा सोई परम प्रचंडा। आत्म अनुभव सुख प्रकाशा तब भव मूल भेद भ्रम नाशा। ज्ञान पंथ कृपान कै धारा परत खगेश होई नहीं बारा। जो निर्विघ्न पंथ निर्वहई सो कैवल्य परम पद लहई। मैं कृत कृत्य भयं अब तव प्रसाद विश्वेश। उपजि राम भगति दृढ़ बीते सकल क्लेश। जयतु संस्कृतम जयतु भारतम। अति सुंदरम न इदानन्तरं पिंटू महोदय किंचित विचारं प्रकटीकरिष्यति। तत्पश्चात् धन्यवाद ज्ञापनम्। ऐक्य मंत्र प्रदीप श्रीवास्तव। आं महोदय, अत्र आवासे पटले उपस्थिताः मम गुरुवर्याः मान्यः अधिकारिगणः अन्य सदस्याः। अति हर्षस्य विषयः अस्ति। अद्य अस्माकं सन्त शिरोमणिः गोस्वामी तुलसीदासस्य उपरि 10 दिशात्मक शिबिरस्य समापनः दिवसः वर्तते। संस्कृत संभाषण प्रतियोगितायां मध्ये सर्वे सदस्याः सम्यक् रूपेण भागं कृतवन्तः। अहं किञ्चित् बिन्दवः उपरि वदामि। अधिकांशतः शिबिर सदस्याः समय उपरि आगतवत्यः। किञ्चित् शिबिर सदस्याः प्रतिनिवेदनम् अहं करोमि। अग्रिम शिबिर मध्ये यः समय उपरि न आगतवत्यः मम निवेदनम् अस्ति, एतत् केवलं मम कृते न, भवतः कृते समय उपरि आगच्छन्तु। द्वितीय निवेदनम् अस्ति, यत्र किमपि अस्माकं प्रशिक्षक महोदय ज्ञानं ददाति तस्य ध्यानपूर्वकेन श्रवणं कुर्वन्तु। लेखनं कार्यं मा कुर्वन्तु, एतत् लाभः मिलिष्यन्ति हि। अतः मनसि अत्रैव आत्मा एव शरीर रूपेण अत्र भवेयुः, एतत् मम निवेदनम्। वयं जानीमः अस्माकं प्रशिक्षक महोदयः, अस्माकं प्रधान शिक्षक महोदय उद्घोषणां कृतवन्तः। अग्रिम शिबिरः भारतीय वैज्ञानिकः आचार्य वराहमिहिरस्य उपरि भविष्यन्ति। 18 शिबिरम्। अति शोभनं विचारः महोदय।
अतः सर्वे शिविर सदस्यां प्रति अहं निवेदनम् अपि करोमि अग्रे शिविर अपि भवेयुः। अनन्तरम् एकः निवेदनम् अपि अस्ति सर्वे शिविर सदस्याः दृष्टिपटले 8:30 10:00 दृष्टिपटले भवन्तु। इतः अद्य तु समापन समारोहः अस्ति। सम्भाषणस्य समापनं न अस्ति। एतत् पूर्वे अस्माकं प्रशिक्षक महोदय अपि कथितवान् वदनस्य कृते समापनं न, समापनं तु केवलं प्रतियोगितायाः कृते अपि नास्ति। अग्रे अपि सम्भाषणं निश्चयेन कुर्वन्तु, मया सह कुर्वन्तु वा गृहे अपि कोऽपि जनाः तेन सह कुर्वन्तु महोदय। इतः अनन्तरं यः जनाः प्रतियोगिता मध्ये प्रथम पुरस्कारः वा द्वितीय तृतीय वा विशेष पुरस्कारः प्राप्तुं करिष्यन्ति तासां प्रति अहं वदामि अस्मिन् शिबिरतः धनराशिरूपेण न मिलिष्यन्ति, अपितु एतत् धनराशिरूपेण अग्रिम शिबिरे योजनं कार्यं भविष्यन्ति। प्रमाणपत्रं सर्वेषु सदस्याः निःशुल्क योजनं भविष्यति। निःशुल्क योजनं। आं महोदय। शोभन महोदय स्पष्टं करणीयं, कारणं न ये प्रथम द्वितीय तृतीय वा विशेष पुरस्कार रूपेण आगमिष्यति, आगामी शिबिरे निःशुल्क रूपेण योजन भविष्यति, तस्य धनराशि न लगिष्यति यथा शुल्कम् अस्ति इति आवश्यकं न। इतः अनन्तरम् अन्तिम निवेदनम् अस्ति यः शिबिर सदस्याः निरन्तरं 2 शिबिरे आगमिष्यन्ति तर्हि प्रमाणपत्रं विगत शिबिरस्य प्रमाणपत्रं मिलिष्यन्ति। अतः निरन्तरं 2 शिबिरं कुर्वन्तु। अन्ते अहं जयतु संस्कृतं जयतु भारतं वदामि। नमो नमः महोदय। धन्यवाद ज्ञापनस्य कृते डॉक्टर लीना चौहान महोदय अस्य अभियानस्य उपाध्यक्ष रूपेण अस्ति। सर्वेभ्यो नमो नमः। आधुनिको भाव संस्कृतं वद अभियानस्य अंतर्गते संत शिरोमणि गोस्वामी तुलसीदासः स्मृतौ अंतर्राष्ट्रीय अंतर्जालीय दिवसात्मक सप्तदिश्य शिबिरं निरन्तरं चलति। अद्य शिरोमणि तुलसीदासस्य शिबिरस्य समापन कार्यक्रमः अस्ति। अद्य शिबिरस्य सर्वे सदस्याः संत श्री शिरोमणि तुलसीदासस्य उपरि स्वविचारं सम्यक् रूपेण प्रकटीकृतवन्तः कृतवत्यः। अहं सर्वप्रथम उद्घाटनकर्ता आधुनिक भाव संस्कृतं वद अभियानस्य प्रधान संरक्षक विशेष सचिव गृह विभागस्य उत्तर प्रदेश शासनस्य च डॉक्टर अनिल सिंह महोदयां प्रति अहं धन्यवादं ज्ञापयामि। भवान् प्रति शिबिरे निरन्तरम् आगत्य अस्मभ्यं प्रेरणादायक विचारं दत्तवान्। महोदय भवतः विचाराः अस्मभ्यं ज्ञानवर्धकम् उत्साहवर्धनं सन्ति। धन्यवाद महोदय। आधुनिको भाव संस्कृतम् अभियानस्य अंतर्गते वरिष्ठ संस्कृत प्रचारकः मुख्यातिथि डॉक्टर मिथिलेश झा महोदयं प्रति अहं धन्यवादं करोमि। भवान् शिबिरे आगत्य अस्मान् संस्कृत भाषायाः ज्ञानं प्रति प्रेरयति स्वविचारैः। इति क्रमे आधुनिक भाव संस्कृतं वद अभियानस्य अंतर्गते मुख्यातिथि वरिष्ठ संस्कृत प्रचारकः संयुक्त निदेशक पेंशन विभागे उत्तर प्रदेश शासने पेंशन विभागे डॉक्टर धर्मेंद्र पति त्रिपाठी महोदयां प्रति अहम् आभारं प्रकटीकरोमि। महोदय तु सर्वदा कथयति यत् शुद्धम् अशुद्धं वा परं सर्वदा संस्कृतं वदनाय अभ्यासरतः प्रयासरतः च अवश्यमेव भवेत्। धन्यवाद महोदय। तदनन्तरं क्रमे विशिष्टातिथि प्रोफेसर एच.के. सिंह पाली विभागाध्यक्ष वीडी कॉलेज पटना महोदयां प्रति अहं धन्यवादं करोमि। महोदय धन्यवाद महोदय। आधुनिको भाव संस्कृतं वद अभियानस्य अंतर्गते वरिष्ठ संस्कृत प्रचारकः मुख्यातिथि डॉक्टर अनिल चौबे महोदयां प्रति अहं हृदयेन धन्यवादं करोमि। महोदय भवान् तु सुन्दरं नवनूतनानि हर्षोल्लसित प्रेरणादायक गीतानि गायन्ति। धन्यवाद महोदय। आधुनिक भाव संस्कृतं वद अभियानस्य अंतर्गते वरिष्ठ हिंदी संस्कृत पत्रकारः साहित्यकारः च श्री महेश मिश्र महोदयां प्रति अहं हृदयेन धन्यवादं करोमि। महोदय
भवान् हिंदी संस्कृतस्य प्रचारं सर्वत्र प्रसारयति। धन्यवाद महोदय। आधुनिको भव संस्कृतं वद अभियानस्य अंतर्राष्ट्रीय मुख्य वक्ता वरिष्ठ संस्कृत प्रचारकः च श्री शैलेन्द्र कुमार सिन्हा महोदयं प्रति अहं धन्यवादं करोमि। आधुनिको भव संस्कृतं वद अभियानस्य अंतर्गते उपाध्यक्ष श्री उग्रनारायण झा महोदयं प्रति अहं हृदयेन धन्यवादं ज्ञापयामि। महोदय, भवान् बहु शोभनं गीतं गायति। प्रतिशिबिरे आगत्य विषये उपरि सम्यक् रूपेण स्वविचारं प्रकटीकरोति। धन्यवाद महोदय। आधुनिको भव संस्कृतं वद अभियानस्य सूत्रधारा डॉक्टर मुकेश कुमार ओझा महोदय, बिहार संस्कृत संजीवनी समाज पटना महोदयं प्रति अहं हृदयेन धन्यवादं करोमि। महोदय, भवान् संस्कृतस्य प्रचाराय प्रसाराय सर्वदा संलग्नः। भवान् अस्मभ्यः सर्वदा समयं ददाति, अस्मान् संस्कृतस्य उत्थानाय प्रेरयति। भवान् कथयति संस्कृत भाषा कठिना न, संस्कृत भाषा शनैः शनैः अभ्यासम् आवश्यकम् अस्ति। महोदय, अस्मिन् संस्कृत सम्भाषण शिबिरस्य सूत्रधारा अस्ति। धन्यवाद महोदय, अहं हृदयेन धन्यवादं करोमि। तदनन्तरम् अहम् आधुनिको भव संस्कृतं वद अभियानस्य अंतर्गते मंच संचालनकर्ता पिंटू महोदयं प्रति अहं धन्यवादं करोमि। महोदय, भवान् मंच संचालनं कार्यं सम्यक् रूपेण प्रचालयति, अतः अहं धन्यवादं करोमि। तत्पश्चात् अहं शिबिरसदस्यां प्रति सर्वे शिबिरसदस्यां प्रति अहं धन्यवादं करोमि। सर्वे शिबिरसदस्याः भवन्तः भवत्यः अस्मिन् शिबिरे सर्वदा आगच्छेयुः, येन वयं मिलित्वा संस्कृताय प्रचारे प्रसारे संलग्ना भूत्वा योगदानं कुर्मः। धन्यवादः। ऐक्यमन्त्रं प्रदीप श्रीवास्तव। सर्वेषां कृते नमः। ऐक्यमन्त्रम्। यं वैदिकामन्त्रदिशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति बुद्धस्तथार्हन्निति बौद्धजैना सत् श्री अकालेति च सिक्खसन्तः शास्त्रेति केचित् प्रकृतिकुमारा स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। ओम शांति शांति शांति। अति सुंदरम शिबिरं समाप्तम् अभवत्। एतत् शिबिरम् इतः अनन्तरं पुनः शिबिरं भारतीय वैज्ञानिक वराहमिहिर उपरि चलिष्यति। सर्वे आगच्छन्तु। अहं निमन्त्रणं ददामि। हृदयेन आभारं व्यक्तं करोमि, स्वागतं करोमि। पुनः आगामि शिबिरे डॉक्टर पांकर पात्रा महोदय, उग्रनारायण झा महोदय, पिंटू महोदय ये निर्णायक मंडले आसन्। अहं निर्णायक मंडलस्य कृते अपि हृदयेन स्वागतं करोमि, धन्यवादं ज्ञापयामि। मित्राणि आगच्छन्ति तर्हि सम्यक् रूपेण शिबिरं भवति। प्रदीप श्रीवास्तव तु अभियन्ता अस्ति, संस्कृत न परन्तु निरन्तरं संस्कृत भाषायाः कृते आगच्छति इति गौरवस्य विषयः। अत्र न केवलं संस्कृतज्ञाः सन्ति, संस्कृत प्रेमिणः अपि अधिकाः सन्ति, ये हृदयेन संस्कृत भाषायाः कृते निरन्तरं चिन्तनं कुर्वन्ति। अतएव ये शिबिरे सदस्याः सन्ति, ये आगत्य विचारं कृतवन्तः सन्ति। अहं हृदयेन आभारं व्यक्तं करोमि। निरन्तरं वयं मिलित्वा
मिलित्वा यदि एतेन प्रकारेण कार्यं करिष्यामः तर्हि निरन्तर संस्कृतभाषायाः प्रचारं भविष्यति, अस्माकं जीवनं सफलं भविष्यति। स्वजीवनस्य उद्धारस्य कृते आध्यात्मिक ज्ञानस्य कृते संस्कृतभाषायाः ज्ञानम् आवश्यकम्। जयतु भारतं, जयतु संस्कृतं, सर्वेषां कृते हृदयेन आभारम्। पुनः पुनः धन्यवादं, पुनः आगच्छन् धन्यवादः। सर्वेषां कृते नमो नमः। धन्यवादः। नमो नमः। नमो नमः। पुनः मिलामः। सर्वेषां नमो नमः। सर्वेषां कृते नमो नमः। शुभरात्रि।